श्रीगुरुभ्यो नमः हरिः ॐ गणाना आन्त्वा गणपतिगम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठरागम् ब्रह्मणाम् ब्रह्मणस्पद आनशृण्वन्ोतिभिः सीदसादनम् महागणपतये नमः महा, प्रणो देवी सरस्वती वाजेभिर्वाजि नीवती धीनामवित्र्यवतु आनो दिवो बृहतः पर्वतादा सरस्वती गजता गन्तु जिज्ञम् हवन् देवी जुजुषाणाघृताची शग्मान् नो वाच मुशती शृणोतु वाग्देव्यै नमः चरणं पवित्रम् विततम् पुराणम् येन पूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन पूताः अतिपाप्मानवरातिन्तरेव श्रीसद्गुरुचरणारविन्दाभ्यान्नमः भद्रम् कर्ण्येभिः सृणुजामदेवाः भद्रम् पश्येवाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागम् सस्तनोभिः यजेव देवहितै यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः ॐ नमस्ते गणपतरे त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धर्तासि त्वमेव केवलम् हर्तासि त्वमेव सर्वम् खल्विदम् ब्रह्मासि त्वम् साक्षादात्मासि नित्यम् ऋतम् वच्मि सत्यम् वच्मि अवध्वम् माम् अवभक्तारम् अवस्रोतारम् अवधातारम् अवा अवधातारम् अवानूचानमवशिष्यम् अवा अवपश्चात्ताते अवपुरस्ताते अवोत्तरात्ता अवदक्षिणात्ताते अवचोर्ध्वात्ता अवधरात्ताते सर्वतो माम् पाहि पाहि समन्तात् त्वं वाङ्मयजस्त्वम् चिन्भजः त्वमानन्दमजस्त्वम् ब्रह्ममजः त्वम् सच्चिदानन्दात्वितीजोसि त्वम् प्रत्यक्षम् ब्रह्मासि त्वम् ज्ञानमजो विज्ञानमजोसि सर्वम् जगदिदम् त्वत्तो जाजते सर्वम् जगदिदम् त्वत्तः स्तिष्ठति सर्वम् जगदिदम् त्वगिलजभेष्यति सर्वम् जगदिदम् त्वगि प्रत्येति त्वम् भूमिरापोनलो निलो नभः त्वम् चत्वारि वा आक्पदानि त्वम् गुडत्र गातीतः त्वम् अवस्थात्र गाधीतः त्वम् देहत्र गाधीतः त्वम् कालत्र गातीतः त्वम् मूलाधारे स्थितोऽसि नित्यम् त्वम् शक्तित्रगात्मकः त्वां योगिनोऽध्यायन्ति नित्यम् त्वम् ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्म भूर्भुवः स्वरो गणादिम्बूर्वच्चार्यभदनन्तरम् अनुस्वारः परतरः अर्धे एन्दुलसितम् तारेण रुद्धम् एतत्तवमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारष्टान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगम्हिता सन्धिः सैषा गाणेशविद्या गणकऋषिः नितृद्गायत्रीच्छन्दः श्रीमहागणपतिर्देवता ओम् नमः